Please like and subscribe to Nisha's Classics and press the bell icon. अस्य श्रीशाकम्भरी कवचं शक्र उवाच शाकम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे कथय षण्मुख स्कन्द उवाच शक्रं शाकम्भरी देव्या कवचं सिद्धिदायकं कथयामि महाभाग शृणु सर्वशुभावहम् अस्य श्रीशाकम्भरी कवचस्य स्कन्दऋषिः शाकम्भरी देवता अनुष्टुप्-छन्दः चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः ध्यानम् शूलं खड्गं च डमरुं दधानामभयप्रदं सिंहासनस्थां ध्यायामि देवी शाकम्भरीमहम् ॐ शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णोरमे नन्दजः पातु नासिकां पातु पार्वती ओष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखं महासरस्वती जिह्वां चामुण्डावतु मे रदां कालकण्ठसती कण्ठं भद्रकाली करद्वयं हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मेऽवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगिशा पातु मे कटिम् उरु मे पातु वामोरुर्जानुनी जगदम्बिका जङ्घे मे चण्डिका पातु पादो मे पातु शाम्भवी शिरप्रभृति पादान्तं पातु मां सर्वमङ्गला रात्रौ पातु दिवा पातु त्रिसन्ध्यं पातु मां शिवा गच्छन्तं पातु तिष्ठन्तं शयानं पातु शूलिनी राजद्वारे च कान्तारे खड्गिनी पातु मां पथि सङ्ग्रामे सङ्कटे वादे नद्युत्तारे महावने ब्राह्मणेनात्मशूलस्य पातु मां परमेश्वरी गृहं पातु कुटुम्बं मे पशुक्षेत्रधनादिकं योगक्षेमं च सततं पातु मे वनशङ्करी इतीदं कवचं पुण्यं शाकम्भर्या प्रकीर्तितं यस्त्रीसन्ध्यं पठेश्चक्रं सर्वापदभिः समुच्यते तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदं च शम् शत्रुक्षयं समाप्नोति कवचस्यास्य पाठतः शाकिनी डाकिनी भूतबालग्रह महाग्रहा नश्यन्ति दर्शनात्रस्ता कवचं पठतस्त्विदं सर्वत्र जयमाप्नोति धनलाभं च पुष्कलं विद्यां वाक्पटुतां चापि शाकम्भर्या प्रसादत आवर्तनसहस्रेण कवचस्यास्य वासवः यद्यत् कामयतेऽभीष्टं तत्सर्वं प्राप्नुयात् ध्रुवम् इति श्रीस्कन्दपुराणे स्कन्दप्रोक्तं शाकम्भरी कवचं सम्पूर्णम्।